आदेश योगादिनाथ शिवयोगे शिवयोगीयुगादिनाथ विद्याधिनाथ प्रणवादिनाथ देवाधिनाथ उदितो निगमाधिनाथ सर्वाधिनाथ इति नो वखमाधिनाथ यस्यामुदेति लयमेति हेव जीवतीदं सर्वचराचरजगल्जाटिलजगन्यामा वात्सल्यमूर्तिरसि पार्वती पाहि पृथिवी विश्वोदयादुदयादिनाथ सनाथयास्मान सत्ये प्रतिष्ठितमिदं त्वयि जीवानात्मनं पल्यास्त्वयेव विततो दिवि योययानः ब्रह्मासि सत्यपुरुरर्थो न लोकान् सत्येन सत्यनाथ सन्तोष एव शसृशामपितोषहेतुः सन्तोषमेव जगतां विरजा भजन्ति सन्तोषताखिलजनोऽषि जनार्दनस्त्वं सन्तोषनाथ इति नाथपन्ते सि तेजः यस्या चला शिरसि भक्त्या जलाब्धियुक्ता यन चन्न समाधि युगायुगारगमपददाविशेषविद्या शेषो वदस्य लथयास्मान् वेदा वदन्ति गणनाथ नाथा पञ्चार्चने प्रथमरचितपुष्करात्मन् सहितं महयन्ति सिद्धाः यदि छुलन्थ गजकन्थ दिळिनाथ नो व्या चन्दोमृतेना सकलोषधिप्रोषवस्त्वं साङ्गा भवन्ति विलाङ्गना जननस्त्वतर्चाः सिद्धासि सिध्ध कव्या। चोरडीगणायै चतुरङ्गलोद्भवोऽस्मान् मायास्वरूपा जनमङ्गलभूमिपाला लोकेशलोकहितभास्करपद्मपाणि मत्स्यावतारमनुरक्ष नमोऽस्तु तुभ्यं मत्स्येन्द्रनाथकृतनाथपन्थप्रवृत्ते ज्योतिस्वरूप जगदीशमहेश्वरेशी ब्रह्माण्डपिण्डगतगोनगणरक्ष रक्षा आदेश एव तव संयते गुरोज्यास्मान् गोरक्षनाथ नवनाथ मयाखिलात्मन् इत्थं श्रीनवनाथयोगिनवकं योगेश्वराणां मुदे पूर्वे योगपरायनो नरहरिनित्यपठोन्मङ्गलम् प्रेष्टें विष्टलयोगपीठौ चिते श्रीरन्द्रनाथविन्द्विते प्रोष्टें विलष्टयोगपीठौचिते श्रीचन्द्रनाथन्विते श्रीगोरक्ष जयन्ति को सवितिथे शाके नवाष्टाष्टको नवनाथ नवमेकतन्द्रहरिनाथ कृतपठन्ति भवताः नवनिधयोष्टसिद्धय स्वयष्टयान्ति तदङ्किते निरक्ताः भावार्धा विधया मनोज्ञविद्यया स्वोपज्ञया व्याख्याया गोरखाख्यातगिरिच भारतगिरायुक्ता प्रयुक्ता च मया प्रख्यातं नवनाथयोगिनवकः सिद्धाः जनाः सादरा मुष्माककरपल्लवेषु निहतं निहितं यत्रे चितं स्थाव्यतां गोरक्षजालन्धरचरपटाष्टडबङ्गकानिफमचन्दराद्याः चौरङ्गे रेवाणकभरति संज्ञा भूम्याम्बभुवर्नवनाथसिद्धाः नवनाथ सिद्धां नमयति अलक् निरञ्जन् इति श्रीनवनाथकवचं सम्पूर्णम्